ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य तत्र षड्विंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः सर्वादौ सूत्रं पठितं चटकाया ऐरक् इति। तत्र वार्तिकमपि पठितं चटकादिति वाच्यम् इति। अतः चटकस्य अपत्यम् अथवा चटकायाः अपत्यम् इत्यस्मिन् अर्थे चाटकैरः इति रूपं भवति इति अस्माभिः दृष्टं। तदनन्तरं तत्रैव वार्तिकं स्त्रियामपत्ये लुग्वक्तव्यः इत्यपि तत्र वार्तिकम् अस्माभिः पठितं। तस्मिन् वार्तिके तत्र अर्थः दृष्टः, नाम तयोः चटकस्य चटकयोः यदि अपत्यं, चटकस्य चटकायाः इत्यनयोः अपत्यं यदि काचित् स्त्री भवति, नाम स्त्रीलिङ्गे भवति, तर्हि सा चटका एव भवति। तत्र अपत्यार्थस्य अपत्यार्थे विद्यमानस्य ऐरक् इति प्रत्ययस्य लुग् भवति इत्यर्थः। ततश्च तत्र चटका इत्येव रूपं भवति इति अस्माभिः दृष्टं। तदनन्तरं सूत्रं पठितं गोधाया ढक् इति। तत्र रूपं पठितं गौधेरः इति रूपम्। अस्य रूपस्य सिद्धिः कृता। तत्र शुभ्रादित्वात् पक्षे तत्र ढक् अपि भवति इत्यपि तत्र अस्माभिः पठितं। पक्षे गौधेयः इत्यपि रूपं साधितं। ततश्च अग्रे अस्माभिः सूत्रं पठितं। ततः परं तत्र गोधाया ढकाम् एतत्तु पठितं। ततः आरगुदीचाम् इति सूत्रं पठितं। तत्र आरगुदीचाम् इत्यत्र आरक् इति प्रत्ययः तेन क्रियते, गोधारः इति रूपं निर्मितं। तत्रैव कश्चन सिद्धान्तः ज्ञातः यत् रकासिद्धे आकारोच्चारणम् अन्यतः विधानार्थं भवति इति पठितं। नाम अन्येषामपि रूपाणां सिद्धिः भवतु, एतदर्थं तत्र आकारोच्चारणम् आकार इति प्रत्यये आरक् इति प्रत्यये कृतं। ततः जडस्यापत्यं जाडारः, षण्डस्यापत्यं षाण्डारः इत्यादीनि रूपाणि साधितानि। तदनन्तरं क्षुद्राभ्यो वा इति सूत्रं पठितं। तत्र अङ्गहीनाः शीलहीनाश्च क्षुद्राः भवन्ति। तद्वाचकेभ्यः शब्देभ्यः ढक् प्रत्ययः भवति, विकल्पेन भवति, पक्षे ढगपि भवति। अतः तत्र काणेरः काणेयः इत्यादीनि रूपाणि सिद्ध्यन्ति इत्यपि पठितं। दासेरः दासेयः इत्यादीनि रूपाणि साधितानि। तदुत्तरम् अस्माभिः सूत्रं तत्र पठितं पितृश्वसुश्छण् इति। नाम पितृश्वसृ इत्यस्मात् शब्दात् छण् इति प्रत्ययः भवति। अणं प्रबाध्य पैतृश्वश्रीयः इति उदाहरणं भवति। ततः ढकिलोपः इति सूत्रं पठितं। नाम पितृश्वसुः अन्त्यस्य लोपः भवति, नाम ऋ वर्णस्य लोपः भवति यदा ढक् परतः भवति। तत्र ढग्विधायकं सूत्रं विशिष्य न दृश्यते इति कृत्वा एतेन ज्ञापकेनैव तत्र ढकः विधानम् उच्यते। पैतृश्वसेयः इत्यपि रूपं भवति इति। तदनन्तरम् अस्माभिः सूत्रं पठितं मातृश्वसुश्च इति। मातृश्वसुश्च इत्यस्मिन् सूत्रे तत्र उच्यते यत् मातृश्वसृ इत्यस्मात् शब्दात् तानि सर्वाणि कार्याणि भवन्ति, यानि कार्याणि पितृश्वसृशब्दात् अस्माभिः प्राक्तनेन सूत्रद्वयेन साधितानि। एवञ्च मातृश्वश्रीयः पैतृश्वसेयः इति रूपद्वयम् अत्रापि लब्धम्। ततः
अस्माभिः चतुष्पाद्भ्यो ढञ् इति सूत्रं पठितं। नाम चतुष्पाद्वाचकाः ये शब्दाः वर्तन्ते तेभ्यः अपत्यार्थे ढञ् इति प्रत्ययः भवति इति। ततः तत्र एतद्धञ् सम्बद्धमेव सूत्रं षष्ठाध्यायस्थं ढे लोपोकद्रुवाः इति अस्माभिः पठितं। नाम तस्य सूत्रस्य सूत्रार्थः दृष्टः। एवञ्च तत्र आहत्य सूत्रद्वयस्य अस्माभिः सूत्रार्थः तत्र दृष्टः। उदाहरणं तु इदानीम् अनयोः द्वयोः अपि सूत्रयोः वर्तते साधनीयम्। तत्र ढेलोपोकद्रुवाः इत्यस्य सूत्रार्थः अस्माभिः दृष्टः आसीत् कद्रुभिन्नस्य उवर्णान्तस्य। नाम तादृशः शब्दः यः उकारान्तः वर्तते परन्तु कद्रुभिन्नः सः शब्दः भवतु, तादृशस्य भस्य लोपः स्यात् ढे परे। अतः भकारस्य लोपः नाम भसंज्ञकस्य लोपः भवति यदा ढ प्रत्ययः परतः भवति इति। तत्र एतावान् विषयः अस्माभिः गतपाठे पठितः आसीत्। अधुना तत्र वयं व्याख्यायाम् अग्रे कः विषयः उच्यमानः वर्तते तं विषयम् अनुसरामः। एवञ्च एतावान् विषयः षड्विंशे पाठे अस्माभिः चर्चितः। अधुना तद्धितप्रकरणस्यास्य तत्र सप्तविंशः पाठः भवति आरब्धः। तत्र किमुच्यते चेत् पाठस्य अन्ते व्याख्यायाः अन्तिमा पङ्क्तिः इत्थं पठिता आसीत् अस्माभिः। व्याख्या नाम तत्पाठगता अन्तिमा पङ्क्तिः तत्र भस्येत्यधिकृतम् ओर्गुणः इत्यस्य ओर् इति षष्ठ्यन्तेन अनुवृत्तेन विशेष्यते तदन्तविधिः तदाह कद्रुभिन्नस्य इति। एतावत्पर्यन्तं वयं पठितवन्तः। अग्रे पश्यन्तु। अलोन्त्यस्य इत्यन्त्यलोपः इति नाम कद्रुभिन्नस्य उवर्णान्तस्य इत्युक्तं। तत्र श्रूयते षष्ठी सूत्रार्थे। सा च सूत्रार्थे श्रूयमाणा षष्ठी कुतः लब्धा इति चेत् सूत्रस्य मूलं पश्यामः यदि तत्रैव एवं रीत्या उल्लिखितं दृश्यते। अकद्रुवाः इति तत्र षष्ठी अस्ति। दीर्घ ऊकारान्तस्य षष्ठीविभक्तेः एकवचनम् अकद्रुवाः इति। अतः ततः एषा षष्ठी अस्माकं कृते अत्र लब्धा वर्तते। तत्र च नञ् तत्पुरुषः अस्ति इत्यपि वयं जानीमः। अग्रे कथयति ओर्गुणापवादः। ओर्गुणः भवति परन्तु तं गुणं प्रबाध्य अत्र लोपः एव प्रवर्तते। तत्र च कथं कस्याम् अवस्थायाम् ओर्गुणः इति प्रवर्तते इति तु उदाहरणे स्पष्टीभविष्यति। नाम प्राप्तं भवति, प्राप्तौ सत्यां ततः तस्य निषेधः अग्रे क्रियते। अग्रे तत्र उच्यते कामण्डलेय इति नाम उदाहरणमुच्यते। उदाहरणं साधनीयं कामण्डलेयः इति। अग्रे कथयति कमण्डलोरपत्यमिति विग्रहः इति। ढकि अर्थात् ढक् केन चतुष्पाद्भ्यो ढञ् इति। वस्तुतः ढक् न स्यात्, ढञ् इति वक्तव्यम्। एवं वा न वा? अयमपि अत्र कश्चन दोषः जातः अस्ति, अतः परिष्करणीयम्। यद्यपि ढकि मध्ये ञि एव स्थापनीयं, नाम की स्थाने ञि इति स्थापनीयं। ढञ् एवं रीत्या।
तर्हि ढञ् ए आदेशे यदि भवतां टीकायां सम्यक् अस्ति तर्हि चिन्ता नास्ति। मम टीकायां तत्र ढकि इति दृश्यते, अतः तत् परिवर्तनीयमेव। यतः चतुष्पाद्भ्यो ढञ् इत्यनेन ढञ् न विधीयते परन्तु ढक् न विधीयते परन्तु ढञ् विधीयते, अतः तत्र किञ्चित् सम्यक् कर्तव्यम्। उच्यते ढकि एयादेशे आदिवृद्धौ जातायां किं लब्धं? कामण्डलु एय इति जातं। ततः उकारलोपः केन? ढेलोपो कद्र्वाः। वयं पश्यन्तः स्मः, कद्रुभिन्नः अपि अस्ति एषः कामण्डलु इति शब्दः, अतः उकारस्य लोपो भवति, भस्य एव भवति। तत्र यस्येति च इति यदि भवति तर्हि तेन तु इकारस्य अकारस्य वा लोपः क्रियते। अतः अत्र यद्यपि भसंज्ञा प्राप्ता परन्तु यस्येति च इत्यस्य प्रवृत्तिः नास्ति, यतः तेन उकारस्य लोपः न क्रियते। अतः अत्र उकारलोपे सति का स्थितिः जायते? कामण्डल एय, कामण्डलेय। सुप्रत्ययः सस्य ऋत्विसर्गे सति कामण्डलेयः इति रूपं सिद्ध्यति। तर्हि कमण्डलोः कमण्डलोः अपत्यं पुमान् कामण्डलेयः इति अस्माभिः स्पष्टीकृतं। प्रयोगः साधितः। अधुना अत्र शङ्क्यते। पश्यन्तु किं कथयति व्याख्याता। ननु कमण्डलुशब्दवाच्यस्य तत्र जलपात्रस्य अचेतनस्य कथम् अपत्ययोगः? एवं खलु। कमण्डलुः भवद्भिः कमण्डलुः इत्याख्यं वस्तु अथवा पात्रविशेषः भवद्भिः सन्न्यासीनां, यतीनाम् अथवा परिव्राजकानां हस्ते दृष्टं स्यात्, अथवा अस्माकं गृहेषु अपि भवन्ति, यज्ञशालासु, पूजागृहादिषु। तर्हि तत्र तत्तु स तु जलपात्रविशेषः, अतः तादृशस्य जलपात्रस्य अचेतनस्य, नाम तस्मिन् तु चेतनत्वं नास्ति, तस्मिन् तु जडत्वं वर्तते, कथम् अपत्ययोगः? नाम तस्मात् तस्य अपत्यं कथं भवितुम् अर्हति, तस्य अपत्येन कथं भवितुं शक्यते इति शङ्का जायते। अस्याः शङ्कायाः निवारणार्थं तत्र कथयति। तदाह किमाह कमण्डलुशब्दश्चतुष्पाद् जातिविशेष इति मूले पश्यन्तु। कमण्डलुशब्दश्चतुष्पाद् जातिविशेषे नाम अयं कमण्डलुशब्दः कश्चन चतुष्पाद् भवति पशुः, तस्य अपि नाम्नः कृते अथवा तस्य अपि एकं नाम वर्तते, सः एतेन व्यवह्रियते इत्यर्थः। समीचीनम्। अतः अत्र अस्माभिः एवं रीत्या समन्वयनं कर्तव्यम्। इतोपि विस्तरेण कः सः पशुः तदर्थं तु अस्माभिः एकवारं कोशः अपि द्रष्टव्यः। कोशे कमण्डलुशब्दस्य कति अर्थाः, केषु केषु अर्थेषु कः च चतुष्पाद् पशुः एतेन ज्ञायते। अग्रे कथयति। अतएव कमण्डलू पदे आदधीत इति बह्वृच ब्राह्मणं सङ्गच्छते इति भावः। नाम बह्वृच ब्राह्मणे क्वचित् एवं पङ्क्तिः कमण्डलुपदे आदधीत इति, तस्मिन् सन्दर्भे तत्र सन्दर्भः वर्तते कमण्डलुशब्दात् कस्यचित् तत्र चतुष्पाद् प्राणिनः, एवं खलु। अत एव तत्र प्रसङ्गः सङ्गच्छते, नाम तत्र ब्राह्मणवचनम् अपि सङ्गच्छते। यतः तत्र कमण्डलुशब्देन पात्रविशेषः न पशुविशेषो गृहीतो वर्तते इति तत्र काचित् स्पष्टता अस्माभिः भवति कर्तव्या। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते।
तत्र अन्यानि अपि उदाहरणानि यथा जाम्बेयः, माद्रबाहेयः, शैतिबाहेयः इत्यादीनि उदाहरणानि अधिकविस्तारार्थं तत्र अस्माभिः वृत्तिग्रन्थे अर्थात् काशिकाग्रन्थे अपि शक्यानि द्रष्टुम्। एतावान् विशेषः एतत् सूत्रगतः अस्ति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। तत्र चतुष्पाद्यो ढञ् इति 35 सूत्रम् आसीत्। इदानीम् अग्रिमं 36 सूत्रं भवति। तच्च सूत्रम् एवं भवति। गृष्ट्यादिभ्यश्च इति। गृष्ट्यादिभ्यश्च इत्यस्मिन् सूत्रस्य पदच्छेदम् आदौ पश्येम। गृष्ट्यादिभ्यः इति एकं पदम्। इदञ्च पदं पञ्चमी विभक्तेः बहुवचने भवति। पदान्तरं भवति अत्र च इति पदम् अव्ययपदं भवति। तत्र गृष्ट्यादिभ्यः इत्यत्र विग्रहः यदि क्रियते तर्हि बहुव्रीहिः ज्ञायते। गृष्टिः आदौ येषां ते गृष्ट्यादयः तेभ्यः गृष्ट्यादिभ्यः इत्युच्यते। एवं खलु? एवं वयं यदि तत्र अनुवर्तनादिकं यदि पश्यामः तर्हि चतुष्पाद्भ्यो ढञ् इत्यस्मात् सूत्रात् ढञ् समर्थानां प्रथमाद्वा तस्यापत्यं तथिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वमपि यथापूर्वमत्र अनुवर्तते। तत्र सूत्रार्थः अस्माभिः कर्तव्यः वर्तते। सूत्रार्थकरणे अत्र क्लेशोऽपि नास्ति। परन्तु ततः अपि पूर्वं गृष्ट्यादिगणः अस्माकं पठनपरम्परानुसारं गृष्ट्यादिः यः गणः तस्मिन् गणे के शब्दाः गणपाठस्य रचयित्रा ऋषिणा पाणिनिना पठिताः तान् शब्दान् वयं पठामः। तत्रोच्यते गृष्टि, हृष्टि, बलि, हलि, विश्रि, कुद्रि, अजबस्ति, मित्रयु आहत्य 8 शब्दाः अस्मिन् गणे दृश्यन्ते। तेभ्यः शब्देभ्यः तत्र ढञ् प्रत्ययः भवति इति। तदेव व्याख्यातारं यदि भवन्तः अनुसरन्ति तत्रापि सः एतद् गणस्थान् पाठान् कृतवान्, एतद् गणस्थान् शब्दान् पठितवान् अस्ति। किं कथयति? गृष्ट्यादिभ्यश्च अण्ढकोरिति मूले पश्यन्तु। किमुक्तम्? एभ्यः नाम गृष्ट्यादिगणे पठितेभ्यः ढञ् इति प्रत्ययः स्यात्, ढञ् प्रत्ययः भवति इति। तत्र उक्तमग्रे अण्ढकोरपवादः नाम तत्र यथायथं तस्यापत्यम् इत्यादिभिः अण् इति प्रत्ययः यदि प्राप्तः भवति गृष्ट्यादिगणे पठितेभ्यः शब्देभ्यः, अथवा स्त्रीभ्यो ढक् इत्यादिना ढक् इति प्राप्तः भवति तर्हि सः न भवति, परन्तु अत्र ढञ् इत्येव प्रत्ययः भवति इति सूत्रस्य अर्थः। नाम एभ्यः ढञ् स्यात् इति वचनस्य अयम् अर्थः अस्माभिः भवति अत्र बोद्धव्यः। तत्र कथयति गृष्टि, हलि, बलि, कुठि, अगस्ति, मित्रयु एते गृष्ट्यादयः। गृष्टि, हृष्टि क्वचित् पाठे हृष्टि इत्यपि दृश्यते। हृष्टि इति पाठः यदि तर्हि 8 शब्दाः, हृष्टि इति शब्दस्य पाठः यत्र न दृश्यते तत्र 7 एव शब्दाः अत्र भवितुम् अर्हन्ति। नाम एवं रीत्या पाठभेदेन अत्र 7 वा 8 वा शब्दाः सन्ति इत्यर्थः। कथयति अत्र अन्त्ययोः ऋषित्वाद् अणप्राप्तः। अन्त्ययौकौ अगस्ति अपि च मित्रयु। अत्र ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यनेन सूत्रेण ऋषित्वात् अणप्राप्तः भवति। समीचीनम्।
अन्ये कति अवशिष्टाः? 5 वा 7 वा 6 वा? नैव, द्वयोः तु परिगणनं जातं खलु। 4 वा 5 वा अवशिष्टाः अन्ये? 4 वा 5 वा? आम्, एवं। गृष्टि हृष्टि, पुनः पठामि। गृष्टि हृष्टि बलि। विश्रि इत्यपि एकः अतिरिक्तः शब्दः श्रूयते। विश्रि, सत्यम्। अत्र तु बालमनोरमाकारेण 6 एव शब्दाः पठिताः। मम हस्ते अन्यः एकः गणपाठः, तत्र 8 शब्दाः दृश्यमानाः वर्तन्ते। अतः 8 शब्दाः यदि, तर्हि अपि समन्वयनं भवितुम् अर्हति। यतः तत्र अपरत्र क्वचित् अगस्ति न दृश्यते। एषः अगस्ति इत्यस्यापि अन्तर्भावं कृतवान् अस्ति। कः? बालमनोरमाकारः। अतः सकृत् अत्र गणपाठाः अस्माभिः सर्वेपि द्रष्टव्याः। वस्तुतः मया अत्र त्रिविधः गणपाठः अधुनैव दृश्यमानः वर्तते। तत्र पाठद्वये तु 8 शब्दाः दृश्यन्ते, यथा गृष्टि हृष्टि बलि हलि विश्रि कुद्रि अजबस्ति मित्रयु। बालमनोरमाकारानुसारेण तु गृष्टि हलि बलि कुठि अगस्ति मित्रयु एवं रीत्या पाठः दृश्यमानः वर्तते। नाम केषुचन शब्देषु तत्र तत्र किञ्चित् प्रयोजनम् अस्ति दृश्यमानम् इति। ततः तत्र अग्रे कथयति। अत्र अन्त्ययोः ऋषित्वाद् अणप्राप्तः। अस्तु, अङ्गीकुर्मः। नाम बालमनोरमानुसारी पाठः एव यदि अस्माभिः दृश्यमानः वर्तते, तर्हि तदनुसारमपि अन्ते यत् शब्दद्वयम् अस्ति, अगस्ति मित्रयोः, अत्र तु अपत्यार्थे ऋष्यन्दकवृष्णिकुरुभ्यश्च इत्यनेन सूत्रेण अण् इति प्रत्ययः भवति प्राप्तः। सम्यक्। अन्ये ये अवशिष्टाः, तेभ्यः सर्वेभ्यः अपि कथयति इतश्चानीयः इति ढक् प्राप्तः इति विवेकः। तेभ्यः सर्वेभ्यः अपि तदेव सूत्रं यदस्माभिः पठितमेव, इतश्चानीयः इति तेन ढक् इति प्रत्ययः प्राप्तः भवति। परन्तु अत्र न तु ऋष्यण अपेक्षितः, न च इतश्चानीयः ढक् अपेक्षितः। उभयोः अपि बाधार्थम् इदम् अत्र सूत्रम् आरब्धं वर्तते, गृष्ट्यादिभ्यश्च इति। तत्र अग्रे उच्यते सकृत्प्रसूता मानुष्यादिरपि गृष्टिः इति। तत्र एकवारं यस्याः प्रसवः जातः भवति, सा काचित् मानुषी अस्ति यदि, नाम काचित् स्त्री अस्ति यदि, तर्हि तस्याः अपि गृष्टिः इति व्यवहारः भवति इति। न तु गौरेव, परन्तु सद्यः प्रसूता या गौः सा एव गृष्टिः इति नोच्यते। मानुषी स्त्री अपि काचित् गृष्टिः भवितुम् अर्हति। समीचीनम्। सकृत्प्रसूता मानुष्यादिरपि गृष्टिः। ततश्च अग्रे कथयति चतुष्पाद्भ्यः इत्यनेन न प्राप्तिः, अतः चतुष्पाद्भ्यो ढञ्। नाम कुतः अयं सर्वो विचारः अत्र अस्ति उच्यमानः इति चेत्, तत्र नाम गृष्टिशब्दः पठितः खलु, तस्य अस्मिन् गणे किं प्रयोजनं, कस्मिन् गणे? गृष्ट्यादिभ्यश्च। कुतः? यतः गृष्टिः तु काचित् गौः भवति, यस्याः प्रसवः सद्यः एव जातः भवति, सा च चतुष्पात्वं भजते। तर्हि तस्याः चतुष्पात्वम् अस्ति, तर्हि चतुष्पाद्भ्यो ढञ् इत्यनेनैव ढञ् भवितुम् अर्हति खलु। कुतः? तस्य गृष्टिति शब्दस्य अन्तर्भावः अत्र गृष्ट्यादिगणे कर्तव्यः। गृष्ट्यादिभ्यश्चिति सूत्रं कुतः वक्तव्यम् इति तादृशजिज्ञासायां जातायामेव अत्र उच्यते, भोः गृष्टिशब्दः केवलः गौवाचकः एव नास्ति। या काचित् महिला स्त्री वर्तते यदि, तर्हि तस्याः अपि तत्र नाम ढञ् प्रत्ययः भवतु
या च चतुष्पाद् नास्ति तदर्थं प्रकृते गृष्टिशब्दः विशेषेण पठितः। अतः इदं बुद्धौ स्थापनीयम्। इदमेव अत्र उच्यमानं वर्तते। किमुक्तवान्? ततश्च चतुष्पाद्भ्यः इत्यनेन न प्राप्तिः, नाम चतुष्पाद्भ्यो ढञ् इत्यनेन तु ढञः प्राप्तिः न भवति, अतः एतेन तु भवति। केन? गृष्ट्यादिभ्यश्च इत्यनेन। समीचीनम्। इति एतावान् विशेषः एतत् सूत्रगतः अपि अत्र यद्यपि आमां सत्यं व्याख्यागतः विशेषः तु समाप्तः, परन्तु अस्माभिः उदाहरणानि अधुना द्रष्टव्यानि सन्ति। मूलं प्रविश्य गार्ष्टेयः इति खलु साधितम्। एवं तर्हि तत्र विग्रहः कर्तव्यः। कः विग्रहः कर्तव्यः इति चेत् गृष्टेः अपत्यं पुमान् इति। अतः तस्मात् तत्र ढञ् इति प्रत्ययः भवति। एयादेशः आदिवृद्धिः गार्ष्टि एय इकारस्य लोपः गार्ष्ट एय गार्ष्टेयः इति प्रयोगः तत्र सिद्धः भवति इति। एवं खलु? अतः अस्य तु सिद्धिः जायते। ततः अग्रे किम् उक्तम्? अन्त्यः एकः शब्दः वर्तते अस्मिन् गणे। कस्मिन् गणे? गृष्ट्यादिगणे। सः च शब्दः कः इति चेत् मित्रयु इति। भवन्तः यदि गृष्ट्यादिगणं पठन्ति, गृष्ट्यादिगणं पश्यन्ति, तर्हि तत्र अस्माभिः द्रष्टुं शक्यते यत् अन्त्यं यत् सूत्रं वर्तते नैव गृष्ट्यादिगणः यः वर्तते तस्मिन् अन्तिमः यः शब्दः क्षन्तव्यः, सूत्रं न, तस्मिन् यः अन्त्यः शब्दः वर्तते सः शब्दः भवति मित्रयु इति। एवं खलु? अतः मित्रयु शब्दविषये अग्रे अस्माभिः विशिष्टा व्यवस्था काचित् पठनीया वर्तते। तत्र कथयति, मूले कथयति मित्रयोरपत्यम् इति। मित्रयोः अपत्यं। तत्र भवन्तः मित्रयु इति शब्दस्य तत्र षष्ठीविभक्तेः एकवचनं चिन्तयन्तु। किं? मित्रयोः इति। यद्यपि मित्र इति शब्दः यः वर्तते खलु तस्य षष्ठीविभक्तेः द्विवचने, सप्तमीविभक्तेः च द्विवचने मित्रयोः इत्येव रूपं भवति, परन्तु प्रकृते तु मित्रयोः इति एकवचनं वर्तते। कस्याः विभक्तेः? षष्ठीविभक्तेः एकवचने एव। अतः तत्र एवमुक्तं मित्रयोः अपत्यम् इति। तत्र अग्रे कथयति ऋष्यणि प्राप्ते ढञ् नाम ऋष्यन्धकवृष्णुकुरुभ्यश्च इत्यनेन तत्र अणप्राप्तः भवति इति। तत्र ऋष्यन्धकवृष्णुकुरुभ्यश्चित् अणैव खलु क्रियते। अतः इति प्राप्ते ढञ्, परन्तु तसः अण अत्र नापेक्षितः इति कृत्वा अणमपि प्रबाध्य प्रकृते ढञ् इत्येव भवति इत्यर्थः। समीचीनम्। अतः तत्र का स्थितिः जायते? मित्रयु ढ इति स्थितिः जायते। मित्रयु ढ इत्यवस्थायाम् अस्माभिः अत्र कानिचन सूत्राणि अन्यानि अपि एतत् शब्दसम्बद्धानि पठनीयानि वर्तन्ते। तेषां शब्दानां चिन्तनं नाम अग्रे या व्यवस्था अत्र चिन्त्यमाना वर्तते तां व्यवस्थामादाय अत्र अस्माभिः इदानीं बुद्धिः कर्तव्या वर्तते। तर्हि रूपं यद्यपि अस्माभिः साधनीयं वर्तते मैत्रेयः। मित्रयुः गोत्रापत्यं पुमान् कः भवति? मैत्रेयः। स्त्रीलिङ्गे चेत् मैत्रेयी इति भवति, परन्तु तयोः द्वयोः अपि साधनाय नाम मैत्रेयः मैत्रेयी इत्यनयोः अपि सिद्ध्यर्थम् अस्माभिः आदौ तत्र
नाम अग्रिमं यत् सूत्रद्वयं वर्तते केकयमित्रयुप्रलयानां यादेर्यः इति दाण्डिनायन हास्तिनायनाथर्वणिकजैम्हाशिनेय वाशिनेया वाशिनायनि भ्रौणहत्यदैवत्य वैक्ष्वाकमैत्रेय हिरण्मयानि इति एतत् सूत्रद्वयं पठनीयं वर्तते। तर्हि व्याख्याता अग्रे सरन् कथयति। तत्र गतपङ्क्तौ भवद्भिः अवधानं कृतं किल, नाम सकृत्प्रसूता मानुष्यादिः अपि गृष्टिः न तु गौरेव अग्रे उक्तं ततश्च चतुष्पाद्भ्यः इत्यनेन न प्राप्तिः इति। नाम तत्र गृष्टि इति शब्दात् गृष्टिशब्दः गोः अर्थे उपयुज्यते अथवा गवार्थे उपयुज्यते इति कृत्वा चतुष्पाद्भ्यो ढञ् इत्यनेन एव तत्र ढञ् प्रत्ययः भवितुम् अर्हति खलु। किमर्थं गृष्ट्यादिगणे गृष्टिशब्दस्य पाठः कर्तव्यः इति चेत् तस्याः एव शङ्कायाः निवारणार्थम् अत्र उक्तमिदं किं नाम यत् गृष्टिशब्दः मानुष्यर्थे अपि उपयुज्यते, नाम मानुषी अपि, नाम काचित् महिला काचित् स्त्री अपि तत्र या सकृत्प्रसूता नाम एकवारं या प्रसूता भवति सा गृष्टिः इति उच्यते। अतः गृष्ट्यादिभ्यश्च इत्यस्मिन् सूत्रे गृष्टिशब्दस्य पाठस्य अपेक्षा अस्ति एव इति। आम्, तत्र उदाहरणं शब्दस्य उदाहरणं गार्ष्टेयः इति। गृष्टिशब्दात् ढञ् प्रत्ययः ढञ् सति तद्धितेषु चामादेः इत्यनेन आदिवृद्धिः स च ऋ वर्णस्य स्थाने आ इति वृद्धिवर्णः भवति, स च रपरस्सन् भवति गार्ष्टि एय भसंज्ञत्वात् टि इत्यत्र विद्यमानस्य इकारस्य लोपः भवति गार्ष्ट एय मेलनेन गार्ष्टेय सुप्रत्ययः सस्य ऋत्वे विसर्गे सति गार्ष्टेयः इति रूपं सिद्धं भवति। समीचीनम्। अन्येपि शब्दाः यथा गणे पठिताः बालमनोरमानुसारं यः गणपाठः अस्माभिः पठितः हलि इति शब्दः वर्तते तत्र हालेयः इति रूपं, बलि इति शब्दः तत्र बालेयः इति रूपं, कुठि इति शब्दः तत्र कौठेयः इति रूपम्, अगस्ति इति शब्दः तत्र आगस्तेयः इति रूपम् अवगन्तव्यम् ढञ् सति। तत्र अन्तिमः शब्दः यः दृश्यते गणे कः मित्रयु इति शब्दः, तस्य शब्दस्य विषये अग्रे विशेषः अस्माभिः इदानीं पठनीयः वर्तते। यद्यपि मित्रयोः अपत्यम् इत्यत्र मया पूर्वमेव उक्तं यत् मित्रयोः इति अत्र मित्रशब्दस्य षष्ठी अथवा सप्तमी विभक्तिः नास्ति, तस्याः द्विवचनम् अत्र न शङ्कनीयम्। अत्र तु मित्रयु इति उकारान्तस्य षष्ठीविभक्तेः एकवचनं भवति मित्रयोः इति। मित्रयोः तत्र द्विवचने मित्रयोः एवं रीत्या रूपाणि तत्र अवगन्तव्यानि, यथा गुरुशब्दस्य रूपाणि भवन्ति तद्वत् इत्यर्थः। समीचीनम्। तदेव तत्र किमुक्तं ऋष्यणि प्राप्ते, तत् पूर्वमपि उक्तवान् आसीत् खलु एषः ग्रन्थकारः, नाम अत्र अन्त्यशब्दद्वयं यदस्ति तत्र ऋष्यण् प्राप्तः भवति केन ऋष्यन्धकवृष्णिकुरुभ्यश्च इत्यनेन, परन्तु तं प्रबाध्य प्रकृते ढञः विधानं भवति इत्यर्थः खलु। तर्हि प्रयोगः साधनीयः वर्तते मित्रयोः अपत्यम् इत्यस्मिन् अर्थे अणप्राप्तः, परन्तु अणं प्रबाध्य ढञ् एव अत्र विधीयते इति कृत्वा ढञ् सति स्थितिः जायते मित्रयु ढञ् इति। मित्रयु ढञ् इत्यवस्थायां तत्र यत् सूत्रं प्राप्तं भवति, यस्य सूत्रस्य प्राप्तिः भवति तत् सूत्रं भवति एवं। सप्तमाध्यायस्थं सूत्रं वर्तते
तृतीयः पादः वर्तते, द्वितीयं तत्सूत्रं भवति। कथं? केकयमित्रयुप्रलयानायादेर्यः इति प्राप्तिव्याजेन इदं सूत्रमत्र व्याख्यातम् अथवा उक्तं वर्तते। यद्यपि अस्य उदाहरणानि कदाचित् स्थलान्तरे उच्येरन् अथवा प्रस्तूयेरन्। पदच्छेदः द्रष्टव्यः। आम्, यस्यां स्थितौ वयं स्मः सा स्थितिः अपि बुद्धौ स्थापनीया। का स्थितिः? तत्र मित्रयुद्धम् इति स्थितिः वर्तते। अतः प्रथमं पदम् अत्र वर्तते सूत्रे, केकयमित्रयुप्रलयानाम् इति। इदं षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। ततः यादेः इति इत्यपि षष्ठीविभक्तेः बहुवचनान्तम् एकवचनान्तम्, अत्र तु एकवचनान्तं वर्तते। ततः इयः इति प्रथमान्तं वर्तते। यादेः इत्यत्र षष्ठीविभक्तिः एव, परन्तु एकवचनं वर्तते। इयः इत्यत्र तु प्रथमाविभक्तिः एकवचनं च वर्तते। समीचीनं। तत्र केकयमित्रयुप्रलयानाम् इत्यत्र इतरेतरयोगद्वन्द्वः वर्तते। केकयश्च मित्रयुश्च प्रलयश्च। केकयमित्रयुप्रलयाः तेषां केकयमित्रयुप्रलयानाम् एवं रीत्या इतरेतरयोगद्वन्द्वः तत्र अवगन्तव्यः। ततः तत्र किं किम् अनुवर्तते इति द्रष्टव्यं। किति च इत्यस्मात् किति अनुवर्तते, तद्धितेषु चामादेः इत्यस्मात् तद्धितेषु इति अनुवर्तते, अचोङ्ण्यणिति इत्यस्मात् ण्यणिति इत्यपि अनुवर्तते। अङ्गस्य अधिकारे इदं सूत्रम् अस्त्येव। किं कथयति व्याख्याता तत् पश्यामः। केकयमित्रयु अग्रे कथयति, तद्धितेषु चामादेः इत्यतः तद्धितग्रहणम् अनुवर्तते। समीचीनं, तत्पठितमेव। अचोङ्ण्यणिति इत्यस्मात् अचोङ्ण्यणिति इति सूत्रं किति च इत्यतः ण्यणितीति किति च इति च, नाम एतत् सूत्रद्वयात्, किं सूत्रद्वयात्? अचोङ्ण्यणिति किति च इत्यतः ण्यणितीति, नाम अचोङ्ण्यणिति इत्यस्मात् ण्यणिति, किति च इत्यस्मात् किति इति च अनुवर्तते इत्यर्थः। तत्पूर्वमपि उक्तं, व्याख्या अत्र उच्यमानमपि अस्माभिः व्याख्यायमानम् अस्ति, नास्ति अन्यः विशेषः। येषाम् इति मूले पश्यन्तु, सूत्रार्थः कृतः। येषां केषां? केकयशब्दस्य, मित्रयुशब्दस्य, प्रलयशब्दस्य च यकारादेः इयादेशः स्यात् खलु। नाम यकारादिः एतेषां यः भवति तावतः समुदायस्य, नाम यस्य आदौ यकारः भवति तावतः समुदायस्य, नाम चिन्तयन्तु, कस्यचित् आदौ यवर्णः वर्तते, तर्हि तद्वर्णसहितस्य सह यसहितस्य तद्वर्णसमुदायस्य लोपः भवति। कदा? नैव लोपः न, इयादेशः भवति। कदा? यदा ञित् प्रत्ययः अथवा णित् प्रत्ययः अथवा कित् प्रत्ययः तद्धितसंज्ञकः परतः भवति तदा। पश्यन्तु, केकय इत्यत्रापि यादिः भागः कियान् वर्तते? एतावान् भागः यादिः वर्तते। तर्हि तस्य स्थाने इयादेशः एतेन सूत्रेण भवति। एवमेव मित्रयु इत्यस्मिन् शब्दे यादिः भागः कियान् वर्तते इति चेत् यु एतावान् भागः यादिः वर्तते। एवमेव प्रलय इत्यस्मिन् शब्दे यादिः भागः कियान् वर्तते इति चेत् एतावान् भागः यादिः भागः भवति। अस्य एतावतः यादिभागस्य स्थाने इय इति आदेशः भवति इति उच्यते एतेन सूत्रेण। एवं खलु। अतः अत्र परन्तु कदा ङित् णित् अथवा कित् तद्धितसंज्ञकः प्रत्ययः परतः भवतु तदा इदमुच्यते। समीचीनम्।
हाँ, अग्रे कथयति आदेशे यकारात् अकारः उच्चारणार्थः। नाम यादेः इयादेशः खलु उच्यते। वस्तुतः तत्र आदेशः यः सूत्रे उक्तः इयः इति, सः तस्मिन् अकारः उच्चारणार्थः वर्तते। वस्तुतः सः आदेशः इ य इति वर्णद्वयरूपः। तत्र तृतीयः अकारः नास्ति, तत्तु उच्चारणसौकर्याय सूत्रे प्रयुक्तः वर्तते। तत्र क्रमशः एकैकस्य उदाहरणं यच्छति। किं? केकयस्य अपत्यं स्त्री कैकेयी इति। तत्र जनपदशब्दात् क्षत्रियादञ् इत्यनेन सूत्रेण केकय इत्यस्मात् शब्दात् तत्र अपत्यार्थे ऐ इति प्रत्ययः भवति। केकय ऐ। ऐ इति ङित् वर्तते, आदिवृद्धिः भवति कैकय समीचीनं। केकय इत्यस्मिन् यादिः समुदायः यः वर्तते य इति वर्णद्वयस्य स्थाने इय इति आदेशः भवति। अतः का स्थितिः जायते? केका इय गुणः भवति केकेय कैकेय कैकेया इति स्थितिः भवति। ततः टिड्ढाणञ् द्वयसजदघ्नञ् मात्रचितठञ् कैं कोरपः इत्यनेन ङीपि सति कैकेय इ भत्वात् अलोपः कैकेय् इ कैकेयी इति रूपं भवति सिद्धं। समीचीनम्। सूत्रे द्वितीयः शब्दः वर्तते मित्रयुशब्दः। तस्य उदाहरणं कथयति। किम्? मैत्रेयिका श्लाघते इत्यस्ति द्वितीयम् उदाहरणम्। एवं खलु? तत्र उदाहरणं निर्मातव्यमस्ति अस्माभिः। मैत्रेयिकया श्लाघते इति। मैत्रेयिकया इति। एवं किल? तर्हि वस्तुतः उदाहरणं किं साधनीयमत्र? मैत्रेयिका इति। उदाहरणे तु तृतीया विभक्तिः वर्तते। अत्र क्व तत्र मैत्रेयिका इत्यस्य आकारान्तस्य शब्दस्य यथा लता इत्यस्य लतया इति भवति खलु, तद्वत् अत्र मैत्रेयिका इत्यस्य तृतीया विभक्तेः एकवचनम् उदाहरणे वर्तते मैत्रेयिकया इति। वस्तुतः उदाहरणं किम् अत्र अस्माभिः निर्मातव्यं? मैत्रेयिका इति उदाहरणं साधनीयं वर्तते। समीचीनम्। तर्हि तत्र अस्य अपि मित्रयुशब्दस्य यादेः इयादेशस्य इदमुदाहरणं भवति इति स्मर्तव्यं। समीचीनं। कथयति अग्रे। मित्रयोः भावः इत्यर्थे, नाम मित्रयुः यः वर्तते, अत्र अपत्यार्थे नास्ति इति स्मरन्तु। मित्रयोः भावः इत्यस्मिन् अर्थे गोत्रचरणात् छलाघात्याकारात् इति एकं सूत्रं तेन सूत्रेण प्रकृते वुञ् इति प्रत्ययः भवति। समीचीनं। का स्थितिः जायते? मित्रयु वुञ् स च ङित् अस्ति इति स्मरन्तु। तर्हि वु स्थाने अकादेशः केन? योरनाकौ। मित्रयु अका। ततः मित्रयु इत्यत्र यः यादिः भागः वर्तते य उ इति, तस्य स्थाने इयादेशः। का स्थितिः जाता? आदिवृद्धिरपि भविष्यति, यतः ङित् अस्ति खलु वुञ्। अतः मैत्र इय अका इति स्थितिः भवति। ततः गुणः मैत्रेय् अक मैत्रेयक इति जायते। एवं खलु? मैत्रेयक इत्यस्मात् स्त्रीत्वविवक्षायां टाप् प्रत्ययः मैत्रेयक आ। मैत्रेयक आ इत्यवस्थायां तत्र प्रत्ययस्थात्कात् पूर्वस्यादिदाप्यसुपः इत्यनेन सूत्रेण ककारात् पूर्वं
यकाराच्च परः वर्तते अकारः, तस्य स्थाने इत्वं भवति। अतः मैत्रेयिका इति रूपं सिद्धं भवति। तस्य मैत्रेयिका इत्यस्य तृतीयाविभक्तेः एकवचने मैत्रेयिकया इति रूपं भवति। अतः मैत्रेयिकया श्लाघते इति तत्र उच्यते। नाम मित्रयोः भावः यः वर्तते तेन भावेन श्लाघते इति। मित्रयु इति मित्रयुः यः वर्तते तस्य भावः इत्यस्मिन् अर्थे अत्र अयं प्रत्ययः कृतः वर्तते। अतः मित्रयुशब्दे यादेः यु इत्येतावतः भागस्य स्थाने इयादेशस्य इदं भवति उदाहरणं। समीचीनम्। तृतीयः शब्दः वर्तते श्लोके सूत्रे प्रलय इति। तस्य उदाहरणं भवति प्रालेयं। तत्र कथयति व्याख्याता प्रलयात् आगतं प्रालेयम् इति। तत आगतः इत्यस्मिन् अर्थे अण् इति प्रत्ययः भवति। अतः प्रलय समीचीनम्। आदिवृद्धिः प्रालेय ततः प्रालेय इत्यत्र प्रालेय मेलनेन प्रालेय तावदेव, नास्ति अन्यत् किमपि। नाम प्रालेय इत्यत्र प्रलय इति खलु आसीत्। अतः तत्र प्रलय इत्यत्र यादेः यादिसमुदायः यः वर्तते तस्य स्थाने इयादेशः खलु कृतः। अतः ततः आदुगुणः इत्यनेन गुणः प्रालेय इति। यदि इयादेशः न स्यात् तर्हि तु प्रालयम् इति भवति स्म। परन्तु प्रयोगः कः अपेक्षितः? प्रालेयम् इति प्रयोगः अपेक्षितः। अतः तत्र यादेः समुदायस्य स्थाने इयादेशव्यवस्था अत्र एवं रीत्या अवगन्तव्या। समीचीनम्। कथयति अत्र सर्वत्र अण् एतदनन्तरं पूर्णविरामं स्थापयन्तु स्पष्टतार्थं, यदि भवतां टीकायां नास्ति। एवमुक्तं खलु प्रलयादागतं प्रालेयम् अण् नाम तत आगतः इत्यनेन अण् अत्र इत्यर्थः। ततः अनन्तरं पूर्णविरामं स्थापयन्तु, यदि भवतां टीकायां नास्ति स्पष्टतार्थम्। ततः अग्रिमं वाक्यं शृण्वन्तु। अत्र सर्वत्र यादेर्यादेशः इत्युदाहरणानि इति। नाम सर्वत्रापि अत्र यादेर्यादेशः भवति। अतः इति इमानि उदाहरणानि अस्य सूत्रस्य भवन्ति इत्यर्थः। मूले तावत् उदाहरणानि न प्रयुक्तानि। तानि उदाहरणानि कदाचित् तत्र स्थलान्तरे कथयेत् एतत् पठितं सूत्रं स्मारयन् व्याख्याता इति अहं चिन्तयामि। समीचीनम्। तर्हि किं कथयति अग्रे? मूले पश्यन्तु। प्राप्ते इति व्याख्याता किं कथयति? प्राप्त इति मूले उक्तम् इति इयादेशे प्राप्ते नाम मित्रयोः अपत्यं पुमान् एवं खलु उक्तं खलु पूर्वं। किं? मित्रयोः अपत्यं ऋष्यणि प्राप्ते। ऋष्यणि प्राप्ते ढञ् भवति। तर्हि स्थितिः का? मित्रयु ढञ्। मित्रयु ढञ् इत्यवस्थायां तत्र नीतिपरतः इयादेशः नाम यु इत्यस्य स्थाने इयादेशः प्राप्यमाणः वर्तते। केन? केकयमित्रयुप्रलयानां यादिर्यः इत्यनेन। परन्तु सः तु इयादेशः नापेक्षितः। कुतः? यतः मित्रयोः अपत्यं पुमान् इत्यस्मिन् अर्थे प्रयोगः कः अपेक्षितः? मैत्रेयः। यदि मित्रयु इत्यस्मात् शब्दात् वयं तत्र ढञ् इति प्रत्ययं कुर्मः, नाम एतस्य सूत्रस्य यदि प्रवृत्तिं कुर्मः, ढञ् प्रत्ययस्तु भविष्यत्येव, परन्तु अस्य सूत्रस्य नाम यु इत्यस्थाने इयादेशस्य प्रवृत्तिं कुर्मः, तर्हि किं भविष्यति? आदिवृद्धिः भविष्यति। अपि च मैत्रयुस्थाने इयादेशः भविष्यति, अपि च ढः स्थाने एय इति भविष्यति। समीचीनं।
तर्हि मेलनेन मैत्रे एवं खलु मैत्रेय एय समीचीनं मेलनेन मैत्रेयेय किम् उदाहरणं भविष्यति तर्हि मैत्रेयेय इति अनिष्टः प्रयोगः अस्माकं सविधे लप्स्यते यः प्रयोगः अत्र नापेक्षितः समीचीनम् इति मैत्रेयेयः इति प्रयोगः नापेक्षितः अपि तु मैत्रेयः इत्येव प्रयोगः अपेक्षितः तदर्थम् अग्रे किं कर्तव्यं कः सः उपायः आश्रयणीयः येन तत्र मैत्रेयेयः इति इयादेशः न स्यात् परन्तु मैत्रेयः इत्येव प्रयोगः यथा लब्धः स्यात् तदर्थं योऽयम् उपायः आश्रयणीयः वर्तते सः उपायः षष्ठाध्यायस्य चतुर्थे पादे अस्ति तत्र उक्तः अतः अस्माभिः तत्र षष्ठाध्याये अधुना प्रवर्तनीयं वर्तते तदर्थम् अग्रिमं सूत्रं तत्र उक्तं वर्तते तत् सूत्रं भवति एवम् अहं पठामि स्थितिः क्व वर्तते कस्य च प्राप्तिः जायमाना वर्तते तत्सर्वं वयं बुद्धौ स्थापयामः बुद्धौ स्थापयन्तः अग्रिमं सूत्रं वयं पठामः सूत्रम् एवं भवति दाण्डिनायन हास्तिनायनाथर्वणिकजैह्माशिनेयवाशिनायनिभ्रौणहत्यधैवत्यसारवैक्ष्वाकमैत्रेयहिरण्मयानि इति समीचीनम् तत्र सूत्रे एकमेव पदं वर्तते तत्र च इतरेतरयोगद्वन्द्वसमासः वर्तते तत्र कथं विग्रहः कर्तव्यः इति चेत् दाण्डिनायनश्च हास्तिनायनश्च आथर्वणिकश्च जैह्माशिनेयश्च वाशिनायनिश्च भ्रौणहत्यञ्च दैवत्यञ्च सारवञ्च ऐक्ष्वाकञ्च मैत्रेयश्च हिरण्मयञ्च दाण्डिनायन हास्तिनायनाथर्वणिक जैह्माशिनेय वाशिनायनि भ्रौणहत्य दैवत्यसारवैक्ष्वाकमैत्रेय हिरण्मयानि एवं रीत्या इतरेतरयोगद्वन्द्वसमासः अत्र अवगन्तव्यः एकमेव पदम् अत्र सूत्रे भवति समीचीनम् इदानीम् एतेन सूत्रेण अस्माकं स्थितौ नाम मित्रयु ढञ् इत्यवस्थायां केकयमित्रयु प्रलयानां यादेर्यः इत्यनेन सूत्रेण यु इत्यस्य स्थाने इयादेशः यः प्राप्यमाणः वर्तते तस्य इयादेशस्य निवृत्तिः भविष्यति मित्रयु इत्यस्मिन् शब्दे अपि इत्यस्मिन् शब्दे यु इत्यस्य स्थाने इयादेशः भवति परन्तु तद् उदाहरणं भिन्नं प्रसङ्गः अर्थः च भिन्नः तस्य उदाहरणम् अस्माभिः दृष्टमेव मैत्रिकया श्लाघते तत्र मित्रयोः भावे ऊञ् प्रत्ययः अस्माभिः दृष्टः तद् अस्माभिः बुद्धौ स्थापनीयं समीचीनम् अग्रे तावत् इदानीम् अपत्यार्थे तावत् मित्रयु ढञ् इत्यवस्थायां मित्रयु इत्यत्र यु इत्यस्य स्थाने प्राप्तः इयादेशः केकयमित्रप्रलयानाम् इति तस्य निवृत्तिः भविष्यति दाण्डिनायन इत्यादि सूत्रे मैत्रेय इति शब्दपाठसामर्थ्यात् अस्तु मैत्रेय इति शब्दविषये अपि चर्चा तत्र भविष्यति यद्यपि मैत्रेयशब्दप्रसङ्गः एव अत्र प्रधानः परन्तु तत्प्रसङ्गव्याजेन अन्येपि शब्दाः दाण्डिनायन इत्यादि सूत्रे ये व्याख्याताः तेषां शब्दानाम् अपि अत्र अन्वाख्यानम् अथवा रूपसिद्धिः अस्माभिः चिन्तनीया वर्तते अतः व्याख्याता अधुना अस्मान् तत्कर्मणि एव तत्र
योजयन् अस्ति। आम्, इतः पूर्वम् एका पङ्क्तिः प्रायः मया त्यक्ता अभूत्, यद्यपि तस्याः पङ्क्तेः स्वारस्यं तु मया उक्तं, परन्तु पङ्क्तेः आशयः, पङ्क्तिं तामपि पठामः, पठित्वा अग्रे गच्छामः। किमुक्तं प्राप्ते इति एतदनन्तरं पश्यन्तु किमुक्तवान्। कथयति मित्रयोः अपत्ये ढञ् एयादेशे मित्रयु एय इति स्थिते ओर्गुणं बाधित्वा यु इत्यस्य इयादेशे सति आदगुणे मैत्रेयेय इति प्राप्ते सति इत्यर्थः। एषा पङ्क्तिः मया पूर्वं न पठिता, परन्तु अस्याः पङ्क्तेः सर्वमपि स्वारस्यं मया भवतां कृते अर्थः अभिप्रायः भवतां कृते सूक्ष्मतया पूर्वम् उक्तः एव। अतः अस्याः पङ्क्तेः अवगमनं क्लेशाय अस्ति इति नास्ति इति अहं चिन्तयामि। भवतु। दाण्डिनायन् इति इत्यत्र किं कथयति, एतानि निपात्यन्ते, मूले सूत्रार्थः उक्तः, नाम एतानि शब्दस्वरूपाणि निपात्यन्ते इत्यर्थः। कति सन्ति? दाण्डिनायन, हस्तिनायन, आथर्वणिक, जैम्हाशिनेय, वाशिनायनि, भ्रौणहत्य, दैवत्य, सारव, ऐक्ष्वाक, मैत्रेय, हिरण्मय इति एतानि तत्र 11 शब्दस्वरूपाणि सन्ति। तानि एतत् सूत्रेण निपात्यन्ते। सिद्धप्रक्रियस्य तत्र पठनं निपातनं भवति इति, नाम सिद्धा प्रक्रिया येषाम् इति। अतः एकमपि उदाहरणम् इदानीम् अस्माभिः अत्र द्रक्ष्यते। समीचीनम्। कथयति दण्डिनः हस्तिनश्चापत्यं, शब्दद्वयविषये युगपत् कथयन् अस्ति व्याख्याता। किं दाण्डिनायन इति शब्दस्य व्युत्पत्तिविषये, हास्तिनायन इत्यस्य शब्दस्य च व्युत्पत्तिविषये युगपत् कथयन् अस्ति। किं कथयति पश्यन्तु। दण्डिनः हस्तिनश्चापत्यं दाण्डिनायनः हास्तिनायनः इति कथयति। नडादित्वात् फक्, नाम एतत् शब्दद्वयं नडादिगणे पठितं वर्तते। किं दण्डिन् हस्तिन् इति नकारान्तम्, एवं खलु। तर्हि दण्डिन् फक्, अपरत्र हस्तिन् फक्, आदिवृद्धिः आयनादेशः दण्डिन् आयन हस्तिन् आयन इत्यवस्थायाम् अधुना तत्र टेः लोपः स्यात् वा न वा? केन? नस्तद्धिते, नान्तस्य पदस्य टेः लोपः स्यात् तद्धिते परतः। अत्र फक् इति परतः अस्ति एव, अतः नान्तम् अपि इदं पदं वर्तते एव। तर्हि दण्डिन् इत्यत्र इन् इति भागः लुप्तः इति तर्हि किम् अवशिष्टं? दाण्ड् आयन, दाण्डायनः इति अनिष्टः प्रयोगः स्यात्। परन्तु प्रयोगः कः अपेक्षितः? दाण्डिनायनः इति। एवमेव हस्तिन् इत्यत्रापि हास्तायनः इति अनिष्टः प्रयोगः स्यात्, परन्तु प्रयोगः कः अपेक्षितः? हास्तिनायनः इति प्रयोगः अपेक्षितः। समीचीनम्। अत एव तत्र उच्यते किं निपातनात् टिलोपो न, नाम अयं शब्दः साक्षादेव निपात्यते, पृथक्तया सूत्रं न कृतम् एतदर्थं। साक्षात् सिद्धप्रक्रियः अयं शब्दः अत्र सूत्रकारेण यथा अस्ति तथैव पठितः। अतः दाण्डिनायनः हास्तिनायनः इति उदाहरणद्वयम् अत्र तत्र टिलोपाभावः निपात्यते। अन्यथा इन् इति उभयत्र, दण्डिन् इत्यत्र इन्, हस्तिन् इत्यत्र इन् इत्यस्य टिलोपे सति अनिष्टः प्रयोगः प्रसूतः भवति स्म इति एतदर्थम् अत्र द्वयोः निपातनं कृतं। समीचीनम्। अर्थः कः? दाण्डिनायनः पठितः एव अस्माभिः, दण्डिनः अपत्यं, हस्तिनः अपत्यं हास्तिनायनः इति। समीचीनम्। इदानीम् अत्र अन्ये ये शब्दाः वर्तन्ते इतः अग्रे, तेषां शब्दानामपि व्यवस्था अस्माभिः अवगन्तव्या। नाम सर्वत्रापि अत्र अपत्यार्थः नास्ति, अन्येषु शब्देषु भिन्नः भिन्नः अर्थः अपि वर्तते। समीचीनम्। तृतीयः शब्दः कः दृश्यते सूत्रे? तत्र आथर्वणिकः इति शब्दः निपातितः वर्तते। तर्हि तत्र कथयति अथर्वणा प्रोक्तः ग्रन्थः उपचारात् अथर्वा इति। नाम
तत्र अथर्वणाप्रोक्तः ग्रन्थः यः भवति सः अथर्वा इति भवति उपचारात्। नाम यद्यपि तेन प्रोक्तम् इत्यस्मिन् अर्थे तत्र अण् इति प्रत्ययः स्यात्, आथर्वः इति प्रयोगः स्यात्, परन्तु तत्र उपचारात् नाम तद् लक्षणया तत्र अथर्वणाप्रोक्तः ग्रन्थः अपि अथर्वा इत्येव उच्यते खलु। नाम कश्चन अथर्वा वर्तते, तेन प्रोक्तः ग्रन्थः अपि अथर्वा एव, नाम उपचारात् लक्षणया तथा उच्यते। यद्यपि आथर्वः इति स्यात् अण् इति प्रत्ययः, परन्तु एवं लक्षणया अपि एतादृशाः प्रयोगाः साध्यन्ते इति। तर्हि तत्र कथयति तमधीते आथर्वणिकः, नाम अथर्वा इत्याख्यः यः ग्रन्थः वर्तते तस्य ग्रन्थस्य यः अध्ययनं करोति सः कः आथर्वणिकः भवति इति। तत्र वसन्तादिभ्यष्ठक् इति वसन्तादित्वात् ठक् इति कथयति। तर्हि का स्थितिः? अथर्वा इत्यत्र मूलशब्दः कः? अथर्वन् इति शब्दः। ततः ठक् प्रत्ययः, अथर्वन् ठक् इयादेशः। अथर्वन् किति सति आदिवृद्धिः आदौ, आथर्वन् इक, समीचीनम्। आथर्वन् इक मेलनेन आथर्वनिक अणत्वम्, आथर्वणिक सुप्रत्ययः सस्यरुत्वे विसर्गे सति आथर्वणिकः एवं कथयति। अग्रे निपातनात् न टिलोपः, तर्हि अत्रापि तद्वदेव नस्तद्धिते इत्यनेन नान्तस्य पदस्य टेः लोपः प्राप्यमाणः आसीत्, परन्तु निपातनवशात् अत्र टिलोपः न भवति इत्युक्तं। समीचीनम्। अतः अथर्वन् शब्दस्य अन् इति तथैव तिष्ठति, अतः अत्र निपातनम् आश्रीयते इति भावः। समीचीनम्। इतः अग्रे ये शब्दाः अत्र उक्ताः सन्ति तेषां शब्दानां विषये वयम् अग्रिमे पाठे पठिष्यामः। तत्रैव च नाम अस्माकं यद् उद्देश्यम् आदाय इदं सूत्रम् अस्माभिः आरब्धं वर्तते, मैत्रेय इति रूपसाधनाय, तस्यापि क्रमशः सिद्धिः अत्रैव भविष्यति। अतः वयं तावत् अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्य पाठस्य अत्रैव उपसंहरणं भवति। अपि च तद्धितप्रकरणस्यास्य तत्र 27 पाठस्यापि अत्रैव समापनं भवति। अग्रिमे पाठे पुनः मिलामः।